रत्नसानुशरासनं रजताद्रिशृङ्गनिकेतनं शिञ्जिनीकृतपन्नगेश्वरमच्युतानलसायकम् क्षिप्रदग्धपुरत्रयं त्रिदशालयैरभिवन्दितम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः पञ्चपादपपुष्पगन्धिपदाम्बुजद्वयशोभितं भाललोचनजातपावकदग्धमन्मथ विग्रहम् भस्मदिग्धकलेवरं भवनाशिनं भवमव्ययम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः मत्तवारणमुख्यचरमकृतोत्तरीयमनोहरम् पङ्कजासनपद्मलोचनपूजिताङ्घ्रिसरोरुहम् देवसिद्धतरङ्गिणीकरसिक्तशीतजटाधरम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः कुण्डलीकृतकुण्डलीश्वरकुण्डलं वृषवाहनम् नारदादिमुनीश्वरस्तुतवैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं शमनान्तकम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः यक्षराजसखं बगाक्षिहरं भुजङ्गविभूषणं शैलराजसुतापरिष्कृतचारुवामकलेवरं क्ष्वेडनीलगलं परश्वतधारिणं मृगधारिणम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः भेषजं भवरोगिणामखिलापदामपहारिणं दक्षयज्ञविनाशिनं त्रिगुणात्मकं त्रिविलोचनं भुक्तिमुक्तिफलप्रदं निखिलाघसङ्घनिबर्हणम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः भक्तवत्सलमर्चतां निधिमक्षयं हरिदम्बरं सर्वभूतपतिं परात्परमप्रमेयमनुपमम् भूमिवारिण भोहुताशन सोमपालितस्वाकृतिं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः विश्वसृष्टिविधायिनं पुनरेव पालनतत्परं संहरन्तमथ प्रपञ्चमशेषलोकनिवासिनं क्रीडयन्तमहरनिशं गणनाथयूथसमावृतं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किन्नु मृत्युः करिष्यति कालकण्ठं कलामूर्तिं कालाग्निं कालनाशनं नमामि शिरसा देवं किन्नु मृत्युः करिष्यति नीलकण्ठविरूपाक्षं निर्मलं निरुपद्रवं नमामि शिरसा देवं किन्नु मृत्युः करिष्यति वामदेव महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किन्नु मृत्युः करिष्यति
देवदेवं जगन्नाथं देवेशं वृषभध्वजम् नमामि शिरसा देवं किन्नु मृत्युः करिष्यति अनन्तमव्ययं शान्तमक्षमालाधरं हरम् नमामि शिरसा देवं किन्नु मृत्युः करिष्यति आनन्दं परमं नित्यं कैवलं पदकारणम् नमामि शिरसा देवं किन्नु मृत्युः करिष्यति स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारिणम् नमामि शिरसा देवं किन्नु मृत्युः करिष्यति किन्नु मृत्युः करिष्यति किन्नु मृत्युः करिष्यति।